नमस्ते सिद्धसेनानी आर्यमत्तरवासिनि कुमारिकालिकापाले कपिले कृष्णपिङ्गले भद्रकाली नमस्तु व्यम्यं महाकाली नमस्तु ते चंडी चण्डे नमस्तु व्यम्यं तारिणी वर्णिनी कात्यायनी महाभागे करालि विजय जये शिखिपि च ध्वज धरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गेटधारिणी गोपेन्द्रन्ये ज्येष्ठे नन्दगोपकुलोद्भवे महिषाश्रुप्रिये नित्यं कौशिकी पीतवासिनी हट्टहासे क्योकमुखे नमस्ते स्तुरणप्रिये उमेशाकङ्हरीश्वेते कृष्णे कल्टवनशिनि हिरण्याक्षि विरूपाक्षि सुधूम्राक्षी नमस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मणे जातवेदसी जम्बूघटकचैतेषु नित्यं सन्निहितालये त्वं ब्रह्मविद्याविद्यानां महानेद्रा च देहिनां स्कन्दमातद्भगवती दुर्गे कान्तावासिनी स्वाकारा स्वधा चैव कलाकाष्ठा सरस्वती सावित्रीवेदमाता च तथा वेदान्त उच्यते